वायुपुराणम् उत्तरार्धम् सप्तविंशोऽध्यायः वैवस्वत मनुवंश कीर्तनम् श्रोत उवाच अनुजस्य विकोक्षेस्तु निमिर्वंशम् निबोधत योऽसौ निवेशयामास पुरं देव पुरोपमं जयन्तमिति विख्यातं गौतमस्याश्रमाभितः यस्यान्ववाये यज्ञे वै जनकादृशी सत्तमात् नेमिर्नाम सुधर्मात्मा सर्वसत्त्व नमस्कृतः आसीत् पुत्रो महाप्राज्ञ इक्ष्वाकोर्भूरि तेजसः सशापेन वसिष्ठस्य विदेह समापद्यत यस्य पुत्रो मिथिर्नाम जनित पर्वभिस्त्रिभिः अरण्यां मत्यमानायां प्रादुर्भूतो महायशाः नाम्ना मिथिरिति ख्यातो जननाज्जनको भवत् मिथिर्नाम महावीर्यो येनासो मिथिलाभवत् राजासौ जनको नाम जनकाच्चाप्युदावसुः उदावसो सुधर्मात्मा जनितो नन्दिवर्धनः नन्दिवर्धनतः शूरः सुकेतुर्नाम धार्मिकः सुकेतोरपि धर्मात्मा देवरातो महाबलः देवरातस्य धर्मात्मा बृहदुच्च इति श्रुतिः बृहदुच्चस्य तनयो महावीर्यप्रतापवान् महावीर्यस्य धृतिमान् सुधृतिस्तस्य चात्मजः सुधृतेरपि धर्मात्मा दृष्टकेतो परन्तपः दृष्टकेतु सुतश्चापि हर्यश्वो नाम विश्रुतः हर्यश्वस्य मरुपुत्रो मरुपुत्र प्रतित्वकः प्रतित्वकस्य धर्मात्मा राजा कीर्तिरथसुतः पुत्रकीर्तिरथस्यापि देवमेढ इति श्रुतः देवमेढस्य विबुधो विबुधस्य सुतो धृतिः महाधृते सुतो राजा कीर्तिराज प्रतापवान् कीर्तिराजात्मजो विद्वान् महारोमेति विश्रुतः महारोम्नस्तु विख्यातः स्वर्णरोमो यजायत महारोम्नस्तु विख्यातः स्वर्णरोमाव्यजायत स्वर्णरोमात्मजश्चापि ह्रस्वरोमाभवन् नृपः ह्रस्वरोमात्मजो विद्वान् क्षीरध्वज इति श्रुतिः उद्भिन्नाकृशता येन सीताराज्ञा यशस्विनी रामस्य महिषी साध्वी सुव्रता तिपतिव्रता शांशपायण उवाच कथं सीता समुत्पन्ना कृष्यमाणा यशस्विनी किमर्थं चाकृषद्राजा क्षेत्रं यस्मिन् बभूवः सुत उवाच अग्निक्षेत्रे कृष्यमाणे अश्वमेधे महात्मनः विधिना सुप्रयुक्तेन तस्मात् सा तु समुत्थिता क्षीरध्वजातो जातस्तो भानुमान्नाम मैथिलः
भ्राता कुशध्वजस्तस्य सकाश्यधिपतिर्नृपः तस्य भानुमतपुत्रः प्रद्युम्नश्च प्रतापवान् मुनिस्तस्य सुतश्चापि तस्मादूर्ज्वः स्मृताः मुनिस्तस्य सुतश्चापि तस्मादूर्जवः स्मृतः ऊर्जवहात्सुतद्वाजः शकुनिस्तस्य चात्मजः स्वागत शकुने पुत्रः सुवर्चास्तत्सुत स्मृतः श्रुतो यस्तस्य दायादः सुश्रुतस्तस्य चात्मजः सुश्रुतस्य जयपुत्रो जयस्य विजयस्सुतः विजयस्य ऋतपुत्र ऋतस्य सुनयस्मृतः सुनयाद्वीतहव्यस्तु वीतहव्यात्मजो धृतिः धृतेस्तु बहुलाश्वभूत् बहुलाश्वसुतकृतिः तस्मिन् सन्तिष्ठते वंशो जनकानां महात्मनाम् इत्येते मैथिला प्रोक्ताः सोमस्यापि निबोधत इति श्रीमहापुराणे वायुप्रोक्ते वैवस्वत मनुवंशकीर्तनं नाम सप्तविंशोऽध्यायः।